ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूतिरुपूलचौराय तस्मै कृष्णाय नमः। संसारमहीर्भस्य बीजाय चूडामणिकृतविधुर्वलयी कृतवास्पि भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीं प्रामाण्यवादः। परमात्मन्न स्वतोग्राह्यं संशयानुपपत्तितः। तर्हि प्रमात्वम् एतावत्पर्यन्तं प्रमात्वं नाम किं तद्वत् तत्प्रकारकत्वम् इति ज्ञातं। तद्वत् तत्प्रकारकत्वे सति तद्वति तत्प्रकारकत्वे सति ज्ञानत्वम् इति वा भवति। तर्हि इदं प्रमात्वं ज्ञाने केन कथं ज्ञायते? स्वतः एव ज्ञायते उत परतः? स्वतः नाम किं? ज्ञानं येन प्रमाणेन जन्यते जायते तेनैव प्रमाणेन ज्ञानगतं प्रामाण्यमपि ज्ञायते वा, उत ज्ञानं येन प्रमाणेन जायते तदपेक्षया अन्यत् किञ्चित् प्रमाणम् अपेक्षते जातस्य ज्ञानस्य प्रामाण्यम् अवगन्तुम् इति तत्र अभिप्रायः। तत्र मीमांसकाः तावत् स्वतः प्रामाण्यवादिनः मीमांसकाः वेदान्तिनश्च। नैयायिकास्तु न तथा परतः प्रामाण्यमेव ते अङ्गीकुर्वन्ति। परम् एतेषां तावत् कुत्र सम्मतम् अस्ति, साम्मत्यं नाम कुत्र अवगम्यते, विरोधः नास्ति इत्युक्तौ अप्रामाण्यं तु परतः एव ज्ञायते इत्यस्मिन् अंशे तु सर्वेषां तावत् सम्मतिरस्ति। अप्रामाण्यं नाम ज्ञानं यज्जातं तत् भ्रमः इति तावत् येन प्रमाणेन भ्रमात्मकं ज्ञानं जातम् उत्पन्नं तेनैव प्रमाणेन तु न ज्ञायते, अन्येनैव प्रमाणेन ज्ञायते इति सर्वेषां मते तावत् तत् समानं। परं प्रामाण्यविषये तावत् एवं रूपेण विरोधः दृश्यते। तर्हि अत्र न्यायवैशेषिकानुसारी अयं ग्रन्थः इति कृत्वा अत्र प्रमात्वं न स्वतोग्राह्यं संशयानुपपत्तितः। तत्र कारणं किम् इत्युक्तौ संशयः नैव स्यात्। यदि प्रमात्वं ज्ञायेत तर्हि संशयः एव न स्यात् इति तत्र कारणमुच्यते नैयायिकैः। तर्हि प्रमात्वं न स्वतोग्राह्यम् इत्युक्तौ स्वतोग्राह्यत्वं नाम किञ्चित् अस्ति, तस्यैव खलु निषेधः न स्वतोग्राह्यं। तर्हि स्वतोग्राह्यत्वं नाम किम् इति तत्र आदौ ज्ञातव्यम्। तर्हि तत्र स्वतोग्राह्यत्वं तत्र मीमांसकैः उच्यते। मीमांसकेष्वपि मीमांसका तत्र सम्प्रदायेपि तत्र मार्गभेदाः सन्ति। नाम तत्रापि प्राभाकरमतं, भाट्टमतं, मुरारिमिश्रमतम् अथवा मिश्रमतम् इति उच्यते। तथा मतत्रयं तावत् प्रसिद्धम्। तेषां प्रत्येकमपि तत्र प्रामाण्यं स्वतोग्राह्यम् इत्यस्य अभिप्रायः तावत् भिन्नः। यतः तैः ज्ञानस्य उत्पत्तौ वा ज्ञानस्य प्रामाण्यग्रहणे वा तत्र भिन्नं भिन्नमेव तत्र तैः अभिप्रीयते। नाम तेषां मतं भिन्नं भिन्नं भवति। तदानुगुण्येन तैः तत्र प्रामाण्यमपि भिन्नं, स्वतःप्रामाण्यमपि तस्य स्वरूपमपि तत्र भिन्नमेव तैः उपपाद्यते। तत्कथम् इति चेत् मीमांसकाः हि प्रमात्वं स्वतोग्राह्यमिति वदन्ति इति सामान्यं, सर्वेषामपि समानं। परं तत्र गुरूणां मते, गुरूणां नाम प्राभाकराणां मते ज्ञानस्य स्वप्रकाशरूपत्वात्, ज्ञानस्य स्वप्रकाशरूपत्वं नाम किम् इति चेत् तत्र स्वविषयकत्वात् नाम प्रामाण्यविषयकत्वात्। स्वप्रकाशकत्वं नाम तस्य प्रामाण्यं ज्ञातुं, ज्ञाने प्रामाण्यं ज्ञातुम् अन्यत् किमपि नापेक्षते। त्रिपुटी अवश्यं तत्र ज्ञाने विषयः भवति। त्रिपुटी नाम किं? ज्ञानं ज्ञाता ज्ञेयः इति त्रिपुटी इति उच्यते। तर्हि अयं घटः घटमहं जानामि इत्येव तेषां ज्ञानं भवति, न तु आदौ अयं घटः इति ज्ञानं तदुत्तरं घटमहं जानामि इति ज्ञानं। परम् अयं घटः घटमहं जानामि अथवा घटमहं जानामि इत्येव तेषां ज्ञानं भवति। तर्हि अत्र किं जातं? घटमहं जानामि इत्यस्य अभिप्रायः कः? घटत्वेन घटमहं जानामि। तर्हि घटत्वेन घटमहं जानामि इत्यत्र ज्ञानद्वयमस्ति।
घटत्वप्रकारक घटविशेष्यकमेकं ज्ञानं घटत्वप्रकारक घटविशेष्यक ज्ञानविषयकम् अपरं ज्ञानं द्वितीयम् इति साधारणतया। किन्तु तेषां द्वितीयं किमिति किमपि नास्ति। एकमेव ज्ञानं ज्ञानविषयकमेव भवति। स्वविषयकं नाम ज्ञानविषयकमेव। तस्मिन् ज्ञाने घटत्वेन घटः विषयः। तर्हि घटत्ववति घटत्वप्रकारकत्वं प्रामाण्यं नाम अयं घटः इति ज्ञानं। प्रामाण्यं किं रूपं तद्वत् तत्प्रकारकत्वरूपं। तर्हि घटत्ववति घटत्वप्रकारकत्वरूपं प्रामाण्यम् अस्ति तत् स्वतः एव ज्ञायते इत्यस्य अभिप्रायः कः इत्युक्तौ घटमहं जानामि इति ज्ञानविषयत्वं घटत्ववति घटत्वप्रकारकत्वे अस्ति इत्यभिप्रायः। किं घटमहं जानामि इति ज्ञानविषयत्वं घटत्ववति घटत्वप्रकारकत्वरूपे प्रामाण्ये अस्ति। इदमेव ज्ञानज्ञेयत्वम् इति उच्यते। तत्रापि अभिप्रायः कः इत्युक्तौ घटमहं जानामि इति यद् ज्ञानमुत्पद्यते तादृशज्ञानस्य उत्पत्तौ यानि प्रमाणान्यपेक्षन्ते अथवा यद्वा तत्र प्रमाणं किं तत्र प्रमाणं भवति नाम किं तत्र अपेक्षते सामग्री का इत्युक्तौ तत्र चक्षुसंयोगादि नाम सन्निकर्षादिरेव तत्र सामग्री। तर्हि सन्निकर्षादिसामग्र्याः नाम यया सामग्र्या घटमहं जानामि इति ज्ञानं जायते तयैव सामग्र्या घटविषयकज्ञाने प्रामाण्यं घटत्ववति घटत्वप्रकारकत्वरूपं प्रामाण्यमपि ज्ञायते। इदमेव तत्र ज्ञानग्राहक यावत् सामग्री ग्राह्यं न वा इत्यादिकं तत्र नीलकण्ठ्याम् उक्तम्। वस्तुगत्या तत्र उक्तः एव विषयः, किन्तु पुनः किमर्थम् उच्यते इत्युक्तौ तत्र एकवारमेव आगतमस्ति, तत् पुनः तथा दृढं नैव स्यात्, अतः पुनः किञ्चित् इतोपि किञ्चित् विवृत्य अत्र उच्यते। अतः पुनः अस्य निरूपणम् अग्रे न भविष्यति। प्रामाण्यवादे एव अस्य पुनः इदं भवति विचारः। तर्हि गुरूणां मते ज्ञानस्य स्वप्रकाशरूपत्वात् तद् ज्ञानप्रामाण्यं तेनैव गृह्यते। तेनैव ज्ञानेन तत्र प्रामाण्यमपि गृह्यते नाम विषयो भवति। गृह्यते नाम किं ज्ञानविषयः। तर्हि ज्ञानज्ञेयत्वं प्रामाण्ये तत्र आगतम् इति। द्वितीयं भवति भाट्टानां मतं। भाट्टानां मते ज्ञानम् अतीन्द्रियं नाम अयं घटः इति यदा ज्ञानं जायते तत् ज्ञानम् अस्माभिर्नैव ज्ञायते। तर्हि कथं ज्ञानस्य ज्ञानं भवति इत्युक्तौ तैः तत्र ज्ञाततालिङ्गकानुमानेन ज्ञानं ज्ञायते इति उच्यते। तेनैव प्रामाण्यमपि ज्ञायते। तस्य अभिप्रायः कः इत्युक्तौ यदा घटादीना सह चक्षुसंयोगः भवति तदा अयं घटः इति ज्ञानं जायते। तेन ज्ञानेन तज्ज्ञानं नैव ज्ञायते। तेन ज्ञानेन ज्ञातता इति किञ्चित् उत्पद्यते। ज्ञातता इति पदार्थान्तरं तेषां मते। इदमपि सविषयकम् नाम अयं घटः इति ज्ञानजन्या या ज्ञातता सा घटत्ववती नाम घटविशेष्यक घटत्वप्रकारिका ज्ञातता इति भवति। सा ज्ञातता तावत् ज्ञायते। तर्हि तत्र अनुमानेन तत्र भवति इति उच्यते। प्रामाण्यं ज्ञायते। तत्र अनुमानप्रयोगः कथं भवति इत्युक्तौ नीलकण्ठ्याम् अन्यादृशम् उक्तम्। अत्र किञ्चित् भिन्नमुच्यते। इयं ज्ञातता घटविशेष्यक घटत्वप्रकारक ज्ञानजन्या। किं घटविशेष्यक घटत्वप्रकारक ज्ञानजन्या घटविशेष्यक घटत्वप्रकारक ज्ञाततात्वात् ज्ञाततायां ज्ञाततात्वम् अस्ति। तर्हि इयं ज्ञातता घटविशेष्यक घटत्वप्रकारक ज्ञानजन्या नाम अयं घटः इति ज्ञानं किं कीदृशं घटविशेष्यक घटत्वप्रकारकं ज्ञानं। तर्हि तादृशज्ञानेन जाता इयं ज्ञातता। किमर्थं घटविशेष्यक घटत्वप्रकारक ज्ञाततात्वात् इति अनुमानेन तत्र ज्ञाततायां घटविशेष्यक घटत्वप्रकारक ज्ञानजन्यत्वम् अनुमीयते। तयैव ते नाम अनुमानेनैव तत्र ज्ञानजन्याया ज्ञातता प्रत्यक्षा तया च ज्ञानमनुमीयते। तर्हि तस्मिन् ज्ञानजन्यत्वं तावदनुमितं तर्हि ज्ञानमप्यनुमितमेव। यतः घटविशेषक घटत्वप्रकारक ज्ञानजन्या इति ज्ञानजन्यत्वम् अनुमितं चेत् ज्ञानमप्यनुमितमेव। तर्हि तस्मिन् ज्ञाने घटविशेषकत्व घटत्वप्रकारकत्वम् अवगतम् इति तदेव खलु प्रामाण्यम्। तर्हि एतादृश अनुमान सामग्री या अस्ति
का सामग्री ज्ञातता इयं ज्ञातता घटविशेषक घटत्व प्रकारक ज्ञानजन्या इत्यनुमिति सामग्री का परामर्शादि सामग्री तयैव यया सामग्र्या अनुमितिर्जायते तयैव सामग्र्या तत्र ज्ञानगतं प्रामाण्यमपि ज्ञायते इति कृत्वा इदमेव ज्ञानज्ञेयत्वरूपं तत्र प्रामाण्यं गृह्यते इति भाट्टानां मते। मुरारिमिश्राः तावत् मुरारिमिश्राणां मते अनुव्यवसायेन ज्ञानं गृह्यते। तेषां किञ्चित् नैयायिक सामीप्यमस्ति तत्र प्रक्रियायां। तेषां मते आदौ अयं घटः इति व्यवसायात्मकं ज्ञानं, तदुत्तरं घटमहं जानामि इति अनुव्यवसायात्मकं ज्ञानं। अनुव्यवसायस्य या सामग्री तयैव व्यवसाये प्रामाण्यमपि गृह्यते, तत्र अन्यत् किमपि नापेक्षते इति ते वदन्ति। तर्हि मुरारिमिश्राणां मते अनुव्यवसायेन ज्ञानं गृह्यते। सर्वेषामपि मते ज्ञानविषयकज्ञानेन तज्ज्ञानप्रामाण्यं गृह्यते। तज्ज्ञानविषयकज्ञानेन, तज्ज्ञानं नाम किम्? अयं घटः इति ज्ञानं नाम घटविशेषकघटत्वप्रकारक ज्ञानविषयकज्ञानेन इदं ज्ञानं गुरूणां मते प्राभाकराणां मते कीदृशम्? अयं घटः घटमहं जानामि इति अनुव्यवसायात्मकमेव ज्ञानं। भाट्टाणां मते किं कीदृशमिदं ज्ञानम्? इयं ज्ञातता घटविशेषक घटत्वप्रकारक ज्ञानजन्या इत्यनुमित्यात्मकं ज्ञानम्। अनुमितिः अपि ज्ञानं। तत्र अनुमितौ कीदृशं ज्ञानं विषयः? घटविशेषक घटत्वप्रकारक ज्ञानं तत्र विषयः। अतः तत्र तज्ज्ञानविषयकज्ञानेन, तज्ज्ञानं नाम घटविशेषकघटत्वप्रकारकज्ञानं, तद्विषयकं यज्ञानं कीदृशं ज्ञानम्? अनुमित्यात्मकं ज्ञानम्। इयं ज्ञातता घटविशेषकघटत्वप्रकारकज्ञानजन्या इति ज्ञानेन तज्ज्ञानप्रामाण्यं गृह्यते। तज्ज्ञानं नाम पुनः घटविशेषकघटत्वप्रकारकज्ञानं, तद्गतं प्रामाण्यं। तज्ज्ञाने यत् प्रामाण्यं तदपि तेनैव गृह्यते। अतः इदमेव स्वतो ग्राह्यत्वं, ज्ञानज्ञाप्यत्वम् इति वा ज्ञानग्राह्यत्वम् इति वा स्वीकर्तुं शक्यते। एवं तर्हि तत्र विषयनिरूप्यं हि ज्ञानम्, अतो ज्ञानवित्तिवेद्यो विषयः। तर्हि तदेव विषयनिरूपकं, निरूप्यं नाम विषयनिरूपकमेव विषयघटनं हि प्रामाण्यं कथं तदेव उच्यते। तर्हि विषयनिरूप्यमेव तत्र ज्ञानं भवति। अतः ज्ञानवित्तिवेद्यः, ज्ञानवित्ति नाम ज्ञानविषयकज्ञानं, वित्तिशब्देन ज्ञानमभिप्रेतं। अतः ज्ञानविषयकज्ञानविषयः, वेद्यः नाम विषयत्वं, ज्ञानविषयत्वं, ज्ञानविषयकज्ञानविषयत्वेन विषयः भवति तत्र प्रामाण्यमपि इत्यतः तत्र न कापि अनुपपत्तिः इति एतावत्पर्यन्तं तत्र मीमांसकानां मतसारांशः। तदुत्तरं तस्य दूषणं क्रियते। इदं किञ्चिदिव उक्त्वा अत्र विरम्यते। न स्वतो ग्राह्यं किमर्थं संशयानुपपत्तितः। यदि ज्ञानस्य प्रामाण्यं स्वतो ग्राह्यं स्यात् तदा अनभ्यासदशापन्नज्ञाने प्रामाण्यसंशयो न स्यात्। अनभ्यासदशापन्नज्ञानम् इत्यस्य अभिप्रायः कः इत्युक्तौ यस्मिन् ज्ञाने प्रामाण्यनिश्चयः न जातं सा अवस्था प्रकृते अनभ्यासदशा। अभ्यासदशा नाम यस्मिन् ज्ञाने प्रामाण्यसंशयो प्रामाण्यनिश्चयः जातः तदा अनभ्यासदशा इति उच्यते। यदा यदा ज्ञाने प्रामाण्यं निश्चितं तदा सा अवस्था नाम सः कालः यः अस्ति सः कालः अभ्यासदशा इति उच्यते। यत्र तु प्रामाण्यस्य निश्चयः न जातः परं नाम इदं कथं भवति इत्युक्तौ ज्ञानस्य द्वेधा अवस्था भवति। ज्ञानस्य फलं किम्? अन्ततो गत्वा पश्यामश्चेत् ज्ञानस्य फलं प्रवृत्तिः, तदुत्तरं कर्म। जानाति इच्छति यतते ततः कर्म। तर्हि रजतार्थिनः इदं रजतमिति ज्ञानं जातम्, इच्छा जाता, प्रवृत्तिर्जाता, तदुत्तरं तत्र गतवान्। यदि तत्र रजतं तेन उपलभ्यते तर्हि तत्र तदानीं किं भवति? तस्य निश्चयः भवति किम् इदं ज्ञानं समीचीनमस्ति इति। किन्तु कदाचिदेवमपि स्यात् पूर्वोत्पन्नं ज्ञानं समीचीनं प्रमा वा न वा इत्यादिकं नास्ति। सः
वारं वारं तस्य इदं रजतमिति ज्ञानं जातं सर्वदा सः गत्वा तत्र रजतं लभते, अतः सः इदं सम्यगेव अस्ति। तर्हि तस्य किम् अस्ति इत्युक्तौ इयमपि अनभ्यासदशा इत्युच्यते। नाम पूर्वोत्पन्नं, नाम इदानीं इदं रजतमिति यत् ज्ञानम् अस्ति तत् प्रमा वा न वा इति निश्चयः अपि न स्यात् तस्य। इदं रजतमिति ज्ञानं जातं, रजतं लब्धम्। इदं रजतमिति ज्ञानं जातं, गत्वा रजतं तेन लब्धम्। तर्हि सा अवस्थापि अनभ्यासदशा। नाम का अवस्था? अत्र अप्रामाण्यनिश्चयो वा नास्ति, प्रामाण्यनिश्चयो वा नास्ति, सा अनभ्यासदशा। कदाचित् अनभ्यासदशायां किं प्रामाण्यसंशयः भवति। नाम यदा प्रामाण्यस्य निश्चयः नास्ति ज्ञाने, नाम इदं ज्ञानं प्रमा इति प्रामाण्यस्य निश्चयः नास्ति ज्ञाने कदाचित्, यदा सा तस्यां दशायां संशयस्तु भवति, इदं ज्ञानं प्रमा वा न वा, मया लभ्यते वा न वा तत्र गत्वा। यतः इदं ज्ञानं प्रमा चेत् तत्र गत्वा मया रजतं लभ्येत, किन्तु अतः तस्य प्रामाण्यसंशयः अपि कदाचित् स्यात्। तर्हि प्रामाण्यसंशयः यदा भवति तादृशसंशयस्तु अनुभूयते। अयं संशयः यदि ज्ञानगतं प्रामाण्यं स्वतो गृह्यते इति उच्यते तदा संशयः न स्यात्। किमर्थं? संशयः कदा न भवति इत्युक्तौ विपरीत निश्चय, नाम संशयः नाम किम्? एकधर्मिकविरुद्धनानाधर्मप्रकारकं ज्ञानं संशयः। तर्हि पर्वतो वह्निमान् न वा इत्याकारक संशयः कदा भवति? पर्वतो वह्निमान् इति वा निश्चयः यदा न भवति, पर्वतो वह्न्यभाववान् इति विपरीत निश्चयो वा। नाम तत्र संवादनिश्चयः विसंवादनिश्चयः कथाचित् वा भवति। नाम संशये यत् कोटिद्वयं, तादृशकोटिद्वये अन्यतरकोटिनिश्चयः यावत्पर्यन्तं न भवति तावत्पर्यन्तं संशयः भवति। यदा तु निश्चयः भवति तदानीं तु संशयो न भवति, यतः निश्चयः संशयं प्रति प्रतिबन्धकः। तर्हि तावत्पर्यन्तं संशयस्तु भवति, किन्तु भवतां नाम मीमांसकानां मते एतावत्पर्यन्तं किमुक्तं? प्रामाण्यं तावत् स्वतो ग्राह्यं, नाम ज्ञानम् उत्पन्नं चेत् तत् प्रमात्मकमेव भवति इति अभिप्रायः। तर्हि अप्रमात्मकं नाम प्रमात्मकं वा न वा इत्यादि अविषयकं, नाम प्रामाण्य अविषयकं ज्ञानमेव न उत्पद्यते तेषां मते। सर्वमपि ज्ञानं प्रमात्वनिश्चयसहितमेव भवति। तर्हि प्रमात्वनिश्चयः प्रामाण्य नाम प्रमात्वसंशयप्रतिबन्धकः इति कृत्वा प्रतिबन्धकस्य सत्त्वात् अप्रामाण्यसंशयो वा प्रामाण्यसंशयो वा, प्रामाण्यसंशयः अप्रामाण्यसंशयः इति समानं। तर्हि प्रामाण्यसंशयः यः अनुभूयमानः सः न स्यात्। किमर्थं? तत्र हि यदि ज्ञानं ज्ञातं तदा त्वन्मते प्रामाण्यं ज्ञातमेव इति कथं संशयः? यतः ज्ञानम् उत्पन्नं चेत् तद् ज्ञानं ज्ञातमित्येव। यतः सर्वं नाम मीमांसकानां मते यद्यत् मतत्रये वा भवतु, यद्यद् ज्ञानम् उत्पद्यते तत्सर्वं ज्ञानविषयकमेव ज्ञातं। ज्ञानं ज्ञातं चेत् तदा ज्ञानगतं प्रामाण्यमपि ज्ञातमेव इति कृत्वा संशयः एव तत्र न स्यात्। यदि तु ज्ञानं न ज्ञातं, यदि तत्र ज्ञानं न ज्ञायते इति उच्यते तदा तु धर्मिज्ञानाभावात् कथं संशयः? यतः पूर्वमपि आगतं किं साधारणधर्मवत् धर्मिज्ञानं संशयस्य कारणमिति। धर्मी किं? ज्ञानं कुत्र सा प्रामाण्यसंशयः भवति? ज्ञाने प्रामाण्यसंशयः। ज्ञानम् इदं ज्ञानं प्रमा न वा इत्यत्र ज्ञानं खलु तत्र धर्मी। नाम पर्वतो वह्निमान् न वा इत्यत्र पर्वतः यथा वा धर्मी तद्वत् प्रकृते ज्ञानं धर्मी। प्रायः नेट् प्राब्लम् अस्ति। अस्तु, तेषामेव अस्ति, ते डिस्कनेक्ट् अभवन्। आगच्छतु। एवं श्रूयते वा? पश्यामः। श्रूयते वा? तर्हि ज्ञानं यदि न ज्ञातमित्युच्यते तर्हि धर्मिज्ञानं नास्ति। साधारणधर्मवत् धर्मिज्ञानं तत्र संशये कारणं भवति। तर्हि धर्मिज्ञानं यदि न स्यात्, धर्मिज्ञानाभावे तत्र कारणाभावात् संशयः ज्ञानधर्मिकप्रामाण्यसंशयः अपि न स्यात्। अतः
ज्ञाने अनभ्यासदशायां ज्ञाने प्रामाण्यसंशयः अनुभूयमानः अतः तदन्यथानुपपत्त्या प्रामाण्यं स्वतोग्राह्यम् इति स्वीकर्तुं न शक्यते इति तस्माद् ज्ञाने प्रामाण्यम् अनुमेयम् अतः अनुमानेन अन्यप्रमाणेन नाम किम् ज्ञानं येन प्रमाणेन जायते तत्प्रमाणापेक्षया अन्यप्रमाणेन इत्यर्थः कदाचित् तत्र पूर्वोक्तमतत्रयेपि एकत्र भवति सन्निकर्षः अपरत्र भवति ज्ञाततालिङ्गकपरामर्शादिः तृतीयमते मुरारमिश्राणां मते व्यवसायात्मकं ज्ञानं तत्त्रयापेक्षया अन्यदेव तत्र सफलप्रवृत्तिजनकत्वादिलिङ्गक परामर्शः एव तत्र अनुमितिरेव तत्र अपेक्षते इति उच्यते तदग्रे भवतु तर्हि एतावत्पर्यन्तं तत्र अन्त्यतो गत्वा अनभ्यासदशायां प्रामाण्यसंशयान्यथानुपपत्त्या तत्र ज्ञानगतं प्रामाण्यं परतः एव गृह्यते इति स्वीकर्तव्यम् इति तत्र वदन्ति इदम् अत्रैव भवतु।